ಮಿತ್ರ ನಮೋ ನಮಃ ಸಂಭಾಷಣವರ್ಗಂತರ ಪ್ರಗತಶಿಕ್ಷಣಾ ಅಭ್ಯಾಸಪುಸ್ತಕು ಶಕ್ಮಸ್ ಪಾಠೆ ವಯಸ್ ಕಿತ್ ವಿಧಾಥ್ಯಾ ಕೂತ ಇಸ್ಯರು ಶಿ ವೇ

उन्नतः वामनः इति वा उन्नता वामना इति वा उक्तं नास्ति किमर्थम् इति चेत् एषः शब्दः विशेषणं भवति पुरतः यः शब्दः भवति तस्य लिङ्गम् अनुसृत्य एतस्यापि प्रयोगः करणीयः भवति ಕಥಂ ವಯಂ ಇ ಕಾನಿಚನ ವಾಕ್ಯಾನಿ ವಹ ಸೂಚನಾ ಅಸ್ತಿ ಅಧಸ್ತನವಾಕ್ಯು ಸ್ಥಿತಾನಿ ರಿಕ್ತಸ್ಥಳ ಉಚಿತೈ ವಿರುದ್ಧ ಶಿವ ಪೂರಯದುಕ್ಯಾಂ ಶುಣುಮ ನಳಿಕೇವೃಕ್ಷ उन्नतः अस्ति जम्बीरवृक्षः वामनः अस्ति दीर्घः अस्ति ह्रस्वः अस्ति युतकं पुरातनम् अस्ति पुस्तकं नूतनम् अस्ति गोविंद स्थूल बालक समीर कृश बाधन बृहत् भवनम्, से गृह लघु गृह द्रोण्या अतिक जलम चषके किंचि क्षीरम अस्ति। सूचना अस्ति स्थूल इति शब्दं स्वीकुर्मः चेत् बालकः स्थूलः बालिका स्थूला पुस्तकं स्थूलम् इति वक्तव्यं भवति एवमेव नूतन इति स्वीकुर्मः चेत् ग्रन्थः नूतनः ೇನೀ ನೂತನಾ ಯುತಕೂತನ ವಿಶೇಷಣ ವಿಶೇಷ್ಯೋ ಸನಲಿಂಗ್ವಾತಿಯ ವಯಂ ಅಗ್ರೆ ಅನಂತರ ಅಭ್ಯಾಸ ಕರಿಷ್ಯಾ ಅಗ್ರಿಮ ಶಬ್ದ ಉಪಯೋಗ

यथा विजयस्य अनन्तरं रिक्तस्थानमस्ति विनयः उन्नतः आवरणे विजयः इति शब्दः अस्ति तद् विजयस्य अपेक्षया विनयः उन्नतः इति वाक्यम् अस्ति तथा अग्रे समीरः चतुरः मधुसूदनः मधुसूदनस्य अपेक्षया समीरः चतुरः रामायणं बृहत् काव्यं रघुवंशः रघुवंशस्य अपेक्षया रामायणं बृहत् काव्यं मम भवतः गृहं विशालं गृहम् मम गृहस्य अपेक्षया भवतः गृहं विशालं बेङ्गलूरु मैसूरुनगरं सुन्दरं नगरं बेङ्गलूरुनगरस्य अपेक्षया मैसूरुनगरं सुन्दरं भाषणं सुलभं लेखनं लेखनस्य अपेक्षया भाषणं सुलभम् अपर्णा कृशा उमा। उमायाः अपेक्षया अपर्णा कृशा इदानीं वयम् अन्यस्य शब्दद्वयस्य अभ्यासं कुर्मः यत्र तत्र यथा यत्र मन्दिरम् अस्ति तत्र भक्ताः गच्छन्ति एतादृशानि वाक्यानि भवन्ति सूचना अस्ति एतेषां पदानां साहाय्येन अन्यानि वाक्यानि लिखतु इति यथा शर्करा पिपीलिकाः यत्र शर्करा तत्र पिपीलिकाः भवन्ति दीपः यत्र दीपः तत्र प्रकाशः भवति क्रीडा बालकाः यत्र क्रीडा तत्र बालकाः भवन्ति विदूषकः यत्र विदूषकः तत्र विनोदः भवति आपणः ಯತ್ರ ತತ್ರ ಭವತಿ. ಉತ್ತಮ ವಯಂ ಇತ ಅನ್ಯಮ್ಮ ಅಭ್ಯಾಸ ಕೂಡ ವಕ್ಯ ಪಠಿತ್ ತತ್ಸಂಬ ಪ್ರಥಮವಾಕ್ಯ ಲಿಖತಿಯ ಸೂಚನಾ ಅಸ್ತಿ यत्र भवान गच्छति तत्र अहमपि आगच्छामि अहमपि आगच्छामि इति द्वितीयं वाक्यं तद् पठित्वा यत्र भवान गच्छति तत्र अहमपि आगच्छामि इति उक्तम् अस्ति एवमेव भवान अपि क्रीडतु यत्र अहम् क्रीडामि तत्र भवानपि क्रीडतु मा गच्छतु यत्र अहं क्रीडामि तत्र मा गच्छतु सर्वे अपि गच्छन्ति यत्र उद्यानम् अस्ति तत्र सर्वे अपि गच्छन्ति वासं मा करोतु यत्र दुष्टः जनः अस्ति तत्र वासं मा करोतु अग्रयस्ति तुमुन गन्तुं पठितुं लेखितुं श्रोतुं

इव लिखतु यथा रमेशः क्रीडति क्रीडाङ्गणं गच्छति रमेशः क्रीडितुं क्रीडाङ्गणं गच्छति अग्रे उमेशः वस्तूनि आनयति आपणं गतवान्

जनाः नाटकं द्रष्टुम् इच्छन्ति सः अस्वस्थः अतः कार्यं करोति न शक्नोति सः अस्वस्थः अतः कार्यं कर्तुं न शक्नोति सङ्गीतं शृणोति भवान् कुत्र गच्छति सङ्गीतं श्रोतुं भवान् कुत्र गच्छति जलं पिबति चषकः आवश्यकः जलं पातुं चषकः आवश्यकः केषाञ्चित् क्रियापदानां तुन्नन्तरूपाणि किञ्चित् विशिष्टानि भवन्ति तानि विशेषरूपाणि सन्ति तानि इदानीं जानीमः उपविशति उपवेष्टुम् उत्तिष्ठति उत्थातुम् अस्ति भवति इति द्वयोरपि रूपं समानं भवितुम् క్రేతుం గృతి గ్రహీతుం పిబతి పాతుం ఆహ్వయతి ఆహ్వాతుం మిలతి మేలితుం వయం పాతుయతి మేలి వయత సమ్య జ్ఞాతవంత अग्रे वयम् एकं परिवर्तनाभ्यासं कुर्मः क्त्वाप्रत्ययान्तरूपं भवति ततः तुमुन् प्रत्ययान्तरूपं प्रति परिवर्तनं करणीयं कथम् इति चेत् वाक्यद्वयम् एवमस्ति कपिलः ग्रन्थालयं गत्वा ग्रन्थं पठति परिवर्तनं कृतमस्ति कपिलः ग्रन्थं पठितुं ग्रन्थालयं गच्छति एतेन क्रमेण अन्यानि वाक्यानि परिवर्तयतु गौरी सखीगृहं गत्वा पुस्तकम् आनयति पुस्तकम् आनेतुं गौरी सखीगृहं गच्छति चित्रकारः चित्रकारः धनं सम्पादयितुं चित्रं लिखति बालिका सम्यक् पठित्वा उत्तीर्णा भवति बालिका उत्तीर्णा भवितुं सम्यक् पठति एषः स्नानं कृत्वा शुद्धः भवति एषः शुद्धः भवितुं स्नानं करोति सम्यक् विचारं कृत्वा कार्यं करोतु कार्यं कर्तुं सम्यक् विचारं करोतु सा पत्रालयं गत्वा पत्रं प्रेषयति पत्रं प्रेषयितुं सा पत्रालयं गच्छति उषा लोकयानस्थानकं गत्वा सख्याः स्वागतं करोति उषा सख्याः स्वागतं कर्तुं लोकयानस्थानकं गच्छति

काश्मीरं गच्छतु सः लेखं लिखित्वा पत्रिकासु प्रकाशयति सः पत्रिकासु प्रकाशयितुं लेखं लिखति मित्राणि वयम् अग्रिमे पाठे पुनः मेलिष्यामः धन्यवादाः नमो नमः